श्रीसुन्दरकाण्डे षड्विंशः सर्गः। प्रसक्ताश्रुमुखीत्येवं ब्रुवन्ती जनकात्मजा अधोमुखमुखी बाला विलप्तुमुपचक्रमे। उन्मत्तेव प्रमत्तेव भ्रान्तचित्तेव शोचति उपावृत्ता किशोरीव विवेष्टन्ति महीतले। राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमत्याहमानीता क्रोशति बलात्तु। राक्षसी वसमापन्ना भर्त्यमाना सुदारुणं चिन्तयन्ती सुदुःखार्ता नाहं जीवितुमुत्सहे। न हि मे जीवितेनार्थो नैवार्थैर्न च भूषणैः वसन्त्या राक्षसी मध्ये विना रामं महारथम्। अस्मसारमिदं नूनमथ वाप्य जरामरमं हृदयं मम येनेदं न दुःखेन वसीर्यते। दिक्मामनार्यामसतीं याहं तेन विना कृता मुहूर्तमपि रक्षामि जीवितं पापजीविता। काच मे जीविते श्रद्धा सुखे वातं प्रियं विना भर्तारं सागरान्ताया वसुधाया प्रियं वदं भिद्यतां भक्षतां वापि शरीरं विसृजाम्यहं न चाप्यहं चिरं दुःखं सखेयं प्रियवर्जिता। चरणेनापि सव्येन न स्पृशेयं निशाचरं रावणं किं पुनरहं कामयेयं विगर्हितं। प्रत्याख्यातं न जानाति नात्मानं नात्मनः कुलं यो नृशंसस्वभावेन मां प्रार्थयितुमिच्छति। छिन्ना भिन्ना विभक्ता वा दीप्ते वाग्नौ प्रदीपिता रावणं नोपतिष्ठेयं किं प्रलापेन वश्चिरं। ज्ञातः प्राज्ञकृतज्ञश्च सानुक्रोशश्च राघवः सत्कृतो निरनुक्रोशः शङ्के मद्भाग्यसंशयात्तु। राक्षसानां सहस्राणि जनस्थाने चतुर्दशाम् येनैकेन निरस्तानि स मां किं नाभिपद्यते। निरुद्धा रावणेनाहमल्पवीर्येण रक्षसा समर्थं खलु मे भर्ता रावणं हन्तुमाहवे। विराधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः स मां किं नाभिपद्यते। कामं मध्ये समुद्रस्य लङ्केयं दुष्प्रदर्शना न तु राघवबाणानां गतिरोधीह विद्यते। किन्नु तत्कारणं येन रामो दृढपराक्रमः रक्षसापहृतां भार्यामिष्टां नाभ्यवपद्यते। इहस्तां मां न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी दर्शनं मर्शयिष्यति। इहस्तां मां न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी दर्शनं मर्शयिष्यति। कृतेति योऽधिगत्वा मां राघवाय निवेदयेतु गृध्रराजोऽपि सरणे रावणेन निपातितः। कृतं कर्म महत्तेन मां तदाभ्यवपद्यतां तिष्ठत रावणत्वं वृद्धेनापि जटायुषां। यदि मामिह जानीयाद्वर्तमानां स राघवः अद्य बाणैरपि क्रुद्धः कुर्यालोकमराक्षसम्। विधिं विधवेश्च पुरीं लङ्कां शोषयेश्च महोदधिं रावणस्य च नीचस्य कीर्तिं नाम च नाशयेतु।
ततो निकतनादानां राक्षसीनां गृहे गृहे यदाहमेवं रुदति तदा भूयो न संशयः। अन्विष्य रक्षसां लङ्कां कुर्याद्रामः स लक्ष्मणः न हि ताभ्यां रिपुर्दृष्टो मुहूर्तमपि जीवति। चिन्ताधूमाकुलपथा क्रुद्रमण्डलसङ्कुला अचिरेण तु लङ्केयं श्मशानसदृशी भवेत्। अचिरेणैव न कालेन प्राप्स्याम्येव मनोरथम्। दुष्प्रस्थानोऽयमाख्याति सर्वेषां वो विपर्ययम् यादृशानीक दृश्यन्ते लङ्कायामशुभानि वै। अचिरेण तु कालेन भविष्यति हतप्रभा। नूनं लङ्का हते पापी रावणे राक्षसाधमे सोषं यास्यति दुर्दर्शा प्रमदा विधवा यथा। पुण्योत्सवसमुत्था च नष्टभर्त्री स राक्षसी भविष्यति पुरी लङ्का नष्टभर्त्री यथाङ्गना। नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे शोष्यामि न चिरादेव दुःखात्तानामिह ध्वनिं। सान्धकारागतद्योतागतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः। यदि नाम ससूरो मां रामो रक्तान्तलोचनः जानीयाद्वर्तमानां हि रावणस्य निवेशने। अनेन तु नृशंसेन रावणेनाधमेन मे समयो यस्तु निर्दिष्टस्तस्य कालोऽयमागतः। अकार्यं येन जानन्ति नैनृता पापकारिणः अधर्मात्तु महोत्पातो भविष्यति हि साम्प्रतम्। नैते धर्मं विजानन्ति राक्षसापि सितासनाः ध्रुवं वां प्रातरासार्धे राक्षसः कल्पयिष्यति। साकं कथं करिष्यामि तं विना प्रियदर्शनं रामं रक्तान्तनयनमपश्यन्ति सुदुःखिता। यदि कश्चित् प्रदाता मे विषस्याद्य भवेदिह क्षिप्रं वैवस्वतं देवं पश्येयं पतिना विना। न जानाज्जीवतीं रामस्तमां लक्ष्मणपूर्वजः जानन्तौ तौ न कुर्यातां नोर्व्यां हि मम मार्गणं। नूनं ममैन शोकेन स वीरो लक्ष्मणाग्रजः देवलोकमितो यातस्त्यक्त्वा देहं महीतले। धन्या देवास्स गन्धर्वा सिद्धाश्च परमर्षयः मम पश्यन्ति ये नाथं रामं राजीवलोचनम्। अथवा किन्नु तस्यार्धो धर्मकामस्य धीमतः मया रामस्य राजर्षिर्भार्यया परमात्मनः। दृश्यमाने भवेत् प्रीतिः सौहृदं नास्त्यपश्यतः नाशयन्ति कृतघ्नास्तु न रामो नाशयिष्यति। किं नु मे न गुणा केचित् किं वा भाग्यक्षये मम याहं सीतामि रामेण हीना मुखेन भामिनी। श्रेयो मे जीवितान्मर्तुं विहीनाया महात्मनः रामादक्लिष्टचारित्राश्चोराश्चत्रुनिबर्हणातु। अथवान्यस्तशस्त्रौ तौ वने मूलफलासिनौ भ्रातरौ हि नरश्रेष्ठौ संवृतौ वनचावनगोचरौ। अथवा राक्षसेन्द्रेण रावणेन दुरात्मना चत्मना घातितौ सूरौ भ्रातरौ रामलक्ष्मणौ। साकमेवं गते काले मर्तुमिच्छामि सर्वदा
न च मे विहितो मृत्युरस्मिन् दुःखेऽपि वर्तते धन्या खलु महात्मानो मुनयस्त्यक्तकिल्बिषा जितात्मानो महाभागो येषां नस्तप्रिया प्रिये प्रियान्न सम्भवेत् दुःखमप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां साहं त्यक्ता प्रियार्हेण रामेण विदितात्मना प्राणां त्यक्ष्यामि पापस्य रावणस्य गतावसम् इति श्रीमद् रामायणे सुन्दरकाण्डे 26 सर्गः।